नमस्कार मित्राणि शुभसन्ध्या। तो OSSTT निमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते एव इदं सत्रं भवति। प्रमुखतः एव वयं पश्यामः बहवः छात्राः तु OSSTT परीक्षार्थं लिखन्ति, किन्तु तेषु केचन एव सन्ति ये खलु प्रथमवारं लिखन्ति, अतः तेषां कृते तु पुनरेकवारम् अभिनन्दनानि। तर्हि आरम्भं कुर्मः। इदानीं भाषाकौशलानां सम्पर्के चर्चां कुर्मः। एतावत्पर्यन्तं वयं भाषाकौशलानां सम्पर्के इत्युक्ते पठनकौशलं, लेखनकौशलं त्यक्त्वा श्रवणकौशलं पुनश्च भाषणकौशलं सम्पर्के चर्चां कृतवन्तः एव। तर्हि सम्प्रति आरम्भं कुर्मः पठनकौशलसम्पर्के। जानीमः पठनकौशलं किं, पठनकौशलस्य विकासं कथं कुर्मः, पठनकौशलस्य विकाससमये के बाधाः सन्ति, काः काः बाधाः सन्ति, ताः बाधानाम् अपि निराकरणमपि कथं कुर्मः तदपि जानीमः। पुनश्च पठनकौशलस्य विभागीकरणमपि कुर्मः एव। तर्हि आरम्भं कुर्मः। पश्यन्तु, यदि भवन्तः अत्र नूतनाः सन्ति तर्हि भवन्तः अत्र इन्स्टाग्राम् मध्ये अनुकरणं कर्तुम् अर्हन्ति। अत्र अहं संस्कृतशिक्षकनियुक्तिसम्पर्के सूचनाः सर्वदा प्रेषयामि एव। पुनश्च यदि भवन्तः प्रत्येकविषयस्य PDF इच्छन्ति तर्हि टेलिग्राम् मध्ये प्रविशन्तु, इतः भवन्तः PDF आदिकं प्राप्स्यन्ति एव। पश्यन्तु, पठनकौशलसम्पर्के किं वदति, भाषाशिक्षणाय तृतीयं सोपानं भवति तदेव उच्यते पठनकौशलम् इति। यतोहि इतः पूर्वं किं किं भवति, प्रारम्भिकसमये श्रवणकौशलम् इति अस्ति, द्वितीयमस्ति किं भाषणकौशलम् इति। अतः एतद्द्वयं परित्यज्य परवर्तिसमये तृतीयसोपाने किम् आगच्छति, पठनकौशलमेव आगच्छति। अर्थात् प्रारम्भिकसमये आगच्छति श्रवणकौशलं, द्वितीय भाषणकौशलं, तृतीयं पठनकौशलं भवति। कदाचित् परीक्षायाम् एषः क्रमः अपि पृच्छति, निम्नोक्तेषु कः क्रमः समीचीनः इति। अर्थात् श्रवण, भाषण, पठन, लेखन, अयं सोपानम् अथ इदं सोपानं किं भवति, समीचीनं भवति एव। छात्राः श्रवणापेक्षया पठनेन अधिकं ज्ञानं लभ्यन्ते। एतद् वाक्यमपि स्मरन्तु। छात्राणां यथा भवन्तः पश्यन्तु, बहवः बालाः सन्ति, भाषणं न कोऽपि इच्छति। यथा कुत्रचित् सभादिकार्यं प्रचलति, सभादिकार्यस्य प्रचलनसमये किं भवति, तत्र एकः आगत्य भाषणं वदति, तस्य भाषणं को श्रोतुम् इच्छति। विद्यालये प्रतियोगिता भवति अथवा कार्यक्रमः भवति, तत्रापि एकः आगच्छति बहिस्तः, सः बहु उत्तमरूपेण भाषणं वदति, तस्य भाषणं न कोऽपि श्रोतुम् इच्छति। अर्थात् श्रवणापेक्षया जनाः पठितुम् अधिकम् इच्छन्ति। यथा भवन्तः पश्यन्तु, एकां कथां भवन्तः श्रोतुम् इच्छन्ति अथवा न पठितुम् इच्छन्ति। अर्थात् समानरूपेण एकः पञ्चतन्त्रस्य कथा अस्ति, पञ्चतन्त्रस्य एकां कथां भवन्तः श्रुत्वा तस्य आनन्दं नेतुम् इच्छति अथवा पठित्वा आनन्दं नेतुम् इच्छति। संशयः नास्ति एव, वयं श्रोतुं तु इच्छामः, किन्तु अस्माकं ज्ञानस्य वर्धनं कुतः भवति इत्युक्ते पठित्वा एव भवति। तत्र ये व्याकरणांशाः सन्ति, तत्र ये पात्राणि सन्ति, तेषां सम्यक् परिचयः पात्राणां, पुनश्च तत्र ये व्याकरणगत विषयाः सन्ति, तान् अपि कुतः प्राप्नुमः इत्युक्ते पठित्वा एव वयम् अधिकं ज्ञानं प्राप्नुमः। प्रश्नः भवितुम् अर्हति, छात्रः श्रवणापेक्षया कुतः अधिकं ज्ञानं प्राप्नोति इत्युक्ते पठित्वा एव। पठनकाले चक्षुकार्यत्रयं करोति। यथा श्रवणम् इति अस्ति, श्रवणस्थाने केवलं कर्णस्य कार्यं प्रचलति, न तु अन्येषां। किन्तु भाषणसमये केवलम् एव मुखस्य कार्यं प्रचलति, न तु अन्येषां। किन्तु पठनसमये कार्यत्रयं प्रचलति चक्षुः। किं किं भवति न, प्रारम्भिकसमये चक्षुः गतिं करोति, अग्रे गच्छति, पृष्ठे आगच्छति, एतत् चक्षुः कार्यं भवति। परवर्तिसमये किं वदति, द्वितीयं भवति स्मृति, इत्युक्ते स्मृत्वा स्थापयति, यत् पश्यति तद् मस्तिष्के अपि स्थापयति। पुनश्च पश्चात् गति इत्युक्ते पुनश्च पृष्ठे गच्छति, इत्युक्ते प्रारम्भिकसमये अग्रे गच्छति, अनन्तरं तत् स्मरणे स्थापयति, यदि स्मरणे न भवति तर्हि पुनश्च पश्चात् गच्छति, पृष्ठे गच्छति। अतः चक्षुकार्यत्रयं तत्र चलति। शान्तशुद्धचित्तेन सह पठेन बहुकालं पर्यन्तं वयं विषयं स्मर्तुं शक्नुमः। यदि शान्तेन वयं पठामः, शान्तचित्तेन यदि उपविश्य वयं पठामः, तर्हि एकं विषयं वयम् अधिककालपर्यन्तं स्मरणे स्थापयितुं शक्नुमः एव। इत्युक्ते एतावत्पर्यन्तम् अस्माकं स्मृतिपटले यत् किमपि स्मरणम् अस्ति, तस्य कारणं वयं तत्सर्वमेव शान्तचित्तेन उपविश्य श्रुतवन्तः इति अथवा पठितवन्तः। एतस्मात् कारणात् अस्ति, न तु भवन्तः तत्सर्वं लिखित्वा मनसि, लिखित्वा तु नास्ति, श्रुत्वा स्थापितवन्तः। श्रवणं बहु न्यूनकालं भवति, किन्तु पठनं लेखनं किं भवति, अधिककालपर्यन्तं भवति। पश्यन्तु, इदानीं पठनस्य श्रेणीविभागः। पठनस्य श्रेणीविभागं पश्यन्तु। पठनं मुख्यतः नाम मुख्यत्रयं तस्य एव कार्यं भवति। एकमस्ति मुखरता इति, द्वितीयमस्ति भावग्रहणीयता, तृतीयमस्ति पठनस्य गतिः।
मुखरता मध्ये किं किम् अस्ति, एकमस्ति सस्वरपठनं, द्वितीयं भवति मौनपठनम्। इत्युक्ते पठनस्य अंशद्वयम् इति वक्तुं शक्नुमः एव। यथा तत्र सस्वरपठनम् अपि चतुर्षु भागेषु विभक्तं भवति। यथा लययुक्तपठनं मौखिकं भवति, आख्यायिकपठनं भवति, गृहपठनं भवति। तद्वदेव मौनपठनम् अपि द्विविधं भवति। एकमस्ति यन्त्रवत् पठनं, द्वितीयं भवति अवघोषपठनम् इति। एतेषां विषये अग्रे अपि अहं विस्तृतरूपेण एतस्य व्याख्यानमपि कारयामि एव, किम् एतस्य प्रकृतम् अर्थम् अस्ति इति। भावग्रहणीयता इत्युक्ते मुखरत इति शब्दस्य अर्थम् एकवारं ज्ञातवन्तः वा? मुखरत इत्युक्ते मुखे एव रतः भवति। मुखे विषय यत् भविष्यति, मुखे सम्पूर्णविषये कथं भविष्यति तदर्थं मुखरता इति भवति। मुखे सम्पूर्णविषयः भवितुं पठनद्वयम्, एकम् अस्ति सस्वर, अन्यम् एकम् अस्ति मौन इति। द्वितीयं भवति भावग्रहणीयता, नाम यद्विषयं वयं पठामः तस्य भावं प्राप्तुं वयं किं कर्तुं शक्नुमः न, तदर्थं पठनद्वयम्, एकमस्ति गहनपठनं, द्वितीयमस्ति विस्तृतपठनम् इति। गहनपठनम् इत्युक्ते किं? विकासार्थक पुनश्च सन्दर्भगतः। तद्वदेव विस्तृतपठनमपि द्विविधमस्ति, एकमस्ति आधारितः, पुनश्च अस्ति विमर्शात्मक इति। पठनस्य गति त्रिविधं भवति। एकमस्ति मन्दपठनं, द्वितीयं भवति सामान्यपठनं, तृतीयमस्ति द्रुतपठनमिति। क्षिप्रगत्या पठनं तदेव भवति द्रुतपठनमिति। सामान्यपठनं, मन्दपठनम्, एवं प्रकारेण पठनस्य श्रेणीविभागः, त्रिषु भागेषु पठनस्य श्रेणीविभागः भवति। एकमस्ति मुखरता, भावग्रहणीयता, पठनगति। तत्र मुखरता अपि द्विविधं भवति। एकमस्ति मौनपठनम्, अन्यमेकं सस्वरं पठनं। भावग्रहणीयता द्विविधं, गहनपठनं, विस्तृतपठनं। पठनस्य गति त्रिविधं भवति। एकमस्ति मन्दपठनं, सामान्यपठनं, द्रुतपठनं। सम्प्रति एतेषां विषये सामान्यरूपेण पश्यामः एव। प्रारम्भिकसमये किम् अस्ति? मुखरता इति। मुखरता इति शब्दस्य अर्थं किं भवति? मुखेन प्रकाशितं पठनं मुखपठनम् इत्युक्ते यत् पठितवन्तः तद् यदि अस्माकं मुखे भवति तदेव किम् उच्यते? मुखरता इति। उच्चस्वरेण तदर्थं पठनं न स्वीकरणीयः। मुखरता मध्ये उच्चस्वरेण अस्माभिः न पठनीयः एव। द्वितीयं किं वदति? मुखरतपठनं द्विविधम् अस्ति। एकमस्ति सस्वरं पठनं, द्वितीयमस्ति मौनपठनम् इति। उच्चस्वरेण पठनं न स्वीकरणीयः, न ग्रहणीयः भवति एव। सस्वरपठनं किम् अस्ति? द्विविधम् अस्ति। एकम् अस्ति यत् स्वरेण सह पठामः तदेव अस्ति सस्वरपठनम्। इत्युक्ते किमपि वयं पठामः तदर्थं वयं किं कुर्मः? स्वरेण पठामः, तदेव किम् उच्यते? सस्वरपठनम् इति। यत्किं वयं पठामः तत् किं भवति? स्वरेण सह पठामः, अतः तद् उच्यते एव सस्वरपठनम् इति। द्वितीयमस्ति श्लोकादीनां सस्वरगानीयं। ये श्लोकाः सन्ति तान् श्लोकान् वयं स्वरेण सह गानं कुर्मः। यदि स्वरेण सह न पठामः चेत् अपि तत् सस्वरपठनम् इति न उच्यते। सस्वरपठनेन किं भवति? स्वरेण सह यदि वयं श्लोकस्य अभ्यासं छात्रान् कारयामः तेन किं भवति? छात्राणां विषयस्मरणं भवति, अथवा श्लोकस्य मुखस्थमपि भवति एव। सस्वरपठनम् अपि चतुर्षु भागेषु विभक्तम् अस्ति। एकं यथा मुखरता इत्यस्य भागद्वयं भवति। एकमस्ति सस्वरपठनं, पुनश्च भवति मौनपठनम् इति। तत्रापि सस्वरपठनमपि चतुर्षु भागेषु विभक्तम्। एकमस्ति लययुक्तपठनं, मौखिकपठनम्, आख्यायिकपठनं, गृहपठनम्। एवं प्रकारेण चतुर्षु भागेषु किं भवति? एतदपि विभागीकरणं भवति। लययुक्त इत्युक्ते लयेन सह पठनम्। एकं श्लोकम् अस्ति अथवा सुभाषितम् अस्ति, तदेव लयेन सह पठामः एव लययुक्तपठनम् इति उच्यते। परवर्ती समये अस्ति मौखिकं पठनं। गद्यमस्ति तद् मौखिकेन एव केवलं वदामः, मुखेन केवलं वदामः, तदेव अस्ति मौखिकपठनम्। इत्युक्ते यति गति विरामचिह्न इत्यादि दृष्ट्वा पठनम्। आख्यायिकपठनम्, एतेषां विषये अग्रे चर्चां कुर्मः एव। मौनपठनं पश्यन्तु। मौनपठनं द्विविधम् अस्ति। एकमस्ति शब्देन विना पठनं मौनपठनम् इति। प्रारम्भिकसमये एतत् स्मरणे स्थापयन्तु। शब्दम्, अत्र मौनपठने किं भवति? शब्दमेव न भवति। मुखमपि कदाचित् उद्घाटितमपि न भवति। अनेन किं भवति? स्मरणशक्तेः वर्धनं भवति। तदर्थं छात्रः स्वप्रकोष्ठः, कक्षाप्रकोष्ठः, यानेषु, कोलाहलस्थानेषु एषा विधिः प्रचलति। यदि पश्यामः चेत् मौनपठनं कुत्र कुत्र भवति? नाम प्रकोष्ठेषु भवति, कक्षाप्रकोष्ठे भवति, यानेषु भवति, कोलाहलस्थानेषु एषा विधिः प्रचलति। यथा भवन्तः रेलयाने गच्छन्ति, तत्र तु भवन्तः एव मुखम् उद्घाट्य स्वरेण सह श्लोकस्य गानं कर्तुं न अर्हति। तत्र भवन्तः मौनेन सह पठितुमेव अर्हति। अतः तेषु स्थानेषु एव मौनपठनं प्रचलति एव। अनेन किं भवति? यः पाठकः भवति सः क्लान्तः न भवति। भवन्ति यदि मुखम् उद्घाट्य पठन्ति चेत् तेन श्रमः गच्छति, क्लान्तः भवितुम् अर्हन्ति, किन्तु अत्र क्लान्तः सः न भवति। अधिकपरिश्रमस्य अपि आवश्यकता न भवति। अत्र अधिकपरिश्रममपि न आवश्यकम् अस्ति। केवलं सः तत्र स्थित्वा एव केवलं विषयमेव पठति।
अतः श्रमम् अपि न गच्छति एव। यन्त्रवत् पठनम् इत्युक्ते मौन अवस्थायां शीघ्रं शीघ्रं पठनं। मौनपठनमपि द्विविधम् अस्ति। एकं यन्त्रवत् पठनम् इत्युक्ते मौन अवस्थायां शीघ्रातिशीघ्रं क्षिप्रगत्या पठनं। द्वितीयमस्ति अवघोषपठनम् इत्युक्ते सामान्यकण्ठेन पठनम् इत्युक्ते विषयं यदि स्मर्तुम् इच्छन्ति तदर्थं भवन्तः किं कुर्वन्ति, तमेव विषयं लघुस्वरं तत्र आगच्छति, अत्यन्तधीरस्वरेण एव यत् पठनं चलति तदेव भवति अवघोषपठनम् इति। ज्ञातवन्तः एव मौनपठनमपि किम् अस्ति, द्विविधमस्ति। एकमस्ति यन्त्रवत् पठनं, द्वितीयमस्ति अवघोषपठनम् इति। तद्वदेव परवर्तिसमये अस्ति भावग्रहणनिमित्तम् इत्युक्ते यद् विषयं भवन्तः पठन्ति तस्य भावं प्राप्तिनिमित्तं किं भवति, अपि किं भावग्रहणीयता आगच्छति। अनेन विषयभावं छात्रहृदयङ्गमं भवति। भावग्रहणीयतामध्ये किं भवति, यद् विषयं छात्रः पठति तं विषयं सः हृदयङ्गमं करोति एव। तदपि द्विविधमस्ति। एकमस्ति गहनपठनं, द्वितीयमस्ति विस्तृतपठनं। गहनपठनमपि पश्यन्तु। गहनपठनमध्ये किमस्ति, अत्यधिककष्टेन बहुपरिश्रमेण चिन्तनेन यत् पठनं भवति तद् गहनपठनं भवति। एकमस्ति विकासार्थं पठनं, द्वितीयमस्ति सन्दर्भगतपठनम् इति। गहनगतपठनं पश्यन्तु। अत्यधिककष्टेन बहुपरिश्रमेण चिन्तनेन यत् पठनं चलति, कष्टकरविषयः अस्ति, विषयस्य बोधनमेव न भवति, अतः बहुपरिश्रमं तत् छात्रः तत्र करोति, अधिकं चिन्तयति, एतादृशं कार्यं कृत्वा यत् पठनं चलति तदेव उच्यते गहनपठनम् इति। गहनपठनं द्विविधमस्ति। एकमस्ति विकासनिमित्तं, द्वितीयमस्ति सन्दर्भगतः। परवर्तिसमये अस्ति विस्तृतपठनम् इति। गहनपठनं विस्तृतपठनं द्विविधमस्ति। अतः अग्रे गहनपठनं ज्ञातवन्तः विकासार्थं भवति, यत् पुनश्च सन्दर्भगतविषयाणाम् अपि स्मर्तुमपि आवश्यकं भवति। परवर्तिसमये अस्ति विस्तृतपठनं। विषयपाठनकाले यदि सन्धि समास कारकादिविषये स्मृति किम् आवश्यकं भवति, विस्तृतविवरणम् आवश्यकं भवति, तदेव किं भवति विस्तृतपठनं। यथा पश्यन्तु, एकम् अनुच्छेदं पठन्ति, अनुच्छेदे किं भवति, सन्धिगत कश्चन प्रश्नः आगच्छति, समासगतविषयः अस्ति, कारकसम्पर्कीयविषय विवरणम् आगच्छति, तस्मिन् स्थाने किं भवति विस्तृतपठनं भवति। तद् कारकगतविषयः किम् अस्ति तद् ज्ञातुं, समासगतविषयः किम् अस्ति तद् ज्ञातुं, सन्धिसम्बन्धीय किं के प्रश्नाः भवन्ति, एतत् सर्वमेव पठनमेव किम् उच्यते, विस्तृतपठनमिति उच्यते। विस्तृतपठनम् अपि द्विविधमस्ति। एकमस्ति आधारितपठनम्, अन्यमेकमस्ति विमर्शात्मकपठनम्। आधारितमध्ये किमस्ति, अन्यविषयं न दृष्ट्वा केवलं प्रासङ्गिकविषयं पठनं। विमर्शात्मकमध्ये किमस्ति, पूर्व आगामिविषयेन सह ज्ञानप्राप्तिः भवति। परवर्ती पश्यन्तु, पठनस्य गति अत्यन्तं महत्त्वपूर्णमेव भवति। पठनस्य गतिः एव किं वदति अत्र, पठनस्य गतिः सामान्यतः त्रिविधमस्ति। एकमस्ति मन्दपठनं, द्वितीयं सामान्यपठनं, तृतीयमस्ति द्रुतपठनम् इति। पठनस्य गतिः त्रिविधमस्ति। एकं किमस्ति, मन्दं, सामान्यं, द्रुत एव। अतः वदति अत्र उच्चैपाठनिषिद्धं स्यात् त्वरा च परिवर्जयेत्। अत्र किं वदति, एकं वाक्यं प्रसिद्धमस्ति न, उच्चैपाठं निषिद्धं, पठनस्य सम्पर्के एकं श्लोकमस्ति, उच्चैः कदापि न पठनीयः, निषिद्धम् इत्युक्ते सम्पूर्णरूपेण वारितमस्ति, त्वरा च परिवर्जयेत्। त्वरा इत्युक्ते शीघ्रं शीघ्रम् अपि त्यागं करणीयं, शुद्धेन अचलचित्तेन पठितव्यं प्रयत्ननः। अर्थात शुद्धेन, शुद्धरूपेण, अचलचित्तेन इत्युक्ते चित्तम् इत्युक्ते मनम् अत्र तत्र न कृत्वा, इत्युक्ते अचलं न कृत्वा, एकस्मिन् स्थाने एकस्मिन् क्षेत्रे एव मनं स्थिरीकृत्वा एव पठितव्यं, पठनीयं, प्रयत्ननः अर्थात् पुनश्च प्रयत्नः अपि करणीयः। मन्दपठनविषये किं वदति पश्यन्तु। मन्दपठनं सन्नैः शनैः पठनम् एव मन्दपठनं भवति। सन्नैः शनैः पठनमेव मन्दपठनम् इति उच्यते। सामान्यपठनं किमस्ति, पठनकाले कुत्रचित् यदि संशयः भवति तर्हि तदेव पुनः पठनमेव सामान्यपठनं भवति। इत्युक्ते अस्माकं पठनसमये यदि कुत्रचित् किं संशयः आगच्छति, द्वितीयवारं तदेव पठनं किम् उच्यते, सामान्यपठनम् इति उच्यते एव। द्रुतपठनं यन्त्रवत् पठनं, यथा यन्त्रं गच्छति क्षिप्रगत्या, तदेव पठनमेव द्रुतपठनम् इति उच्यते। ज्ञातवन्तः। मन्दपठनम् इत्युक्ते सन्नैः शनैः पठनं, विषये कष्टमस्ति चेत् सन्नैः शनैः पठनं। सामान्यपठनं चेत् कुत्रचित् संशयः भवति चेत् किञ्चित् तत्र वेगे किञ्चित् न्यूनता आगच्छति। द्रुतवत् पठनम् इत्युक्ते यन्त्रवत् पठनमेव द्रुतपठनं भवति एव। यथा यन्त्रं कार्यं करोति शीघ्रातिशीघ्रं, तद्वदेव पठनमेव द्रुतवत् पठनम् इति उच्यते एव। किन्तु पश्यन्तु, एतत्तु सर्वम् अभवत् एव, किन्तु विद्यालयक्षेत्रे कीदृशं पठनं प्रचलति तद् अस्माभिः ज्ञातव्यं।
विद्यालयस्तरे पठनम् अस्माकं वयं द्विविधं पश्यामः, यथा सस्वरं पठनं, द्वितीयमस्ति मौनपठनं। कक्ष्याशिक्षणकाले एव भवन्तः पश्यन्ति छात्राः किं कुर्वन्ति, सस्वररूपेण एवं पठन्ति, अन्यथा मौनरूपेण पठन्ति। वयं वदामः छात्रेभ्यः, इदानीं यदि कुत्रचित् संशयः अस्ति एकवारं पुस्तकस्य अवलोकनं कुर्वन्, तदा छात्राणां मौनेन पठन्ति। सस्वरं पठनं कदा भवति इत्युक्ते यदा छात्राणां कृते वयं वदामः सामूहिकरूपेण यदि पठनं चलति तदेव भवति सस्वरं पठनम् इति, तस्मिन् क्षेत्रे चलति एव। सस्वरपठने स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति। यदि भवन्तः मुखम् उद्घाट्य वदन्ति तत्र अधिकः श्रमः गच्छति, यथा इदानीम् अहं वदामि अत्र अधिकः श्रमः गच्छति। मौनेन भवन्तः तत् सर्वं शृण्वन्ति लिखन्ति चेत् तत्र परिश्रमः गच्छति। अतः सस्वरपठनेन स्वरयन्त्रस्य मुखस्य च उपयोगात् अधिकः परिश्रमः भवति एव। मौनपठने परिश्रमः स्वल्पः भवति। मौनपठने तथा कष्टं न आगच्छति, मौनम् एव मुखं पिधानं कृत्वा वदति, अतः तत्र अधिकः परिश्रमः न गच्छति। मौनपठनस्य अभ्यासः छात्राणां कृते अत्यन्तम् आवश्यकं। पश्यामः चेत् मौनपठनस्य अभ्यासः केषां कृते आवश्यकमस्ति, अत्यन्तं न इत्युक्ते छात्राणां कृते अत्यन्तम् आवश्यकं भवति। तेन दीर्घकालं पठितुम् अल्पेन कालेन बहिः अध्येतुमपि शक्नोति एव। स तत्र बहु न्यूनं परिश्रमं करोति, पुनश्च तमेव परिश्रमम् आधारीकृत्य सः बहुकालपर्यन्तं तमेव विषयं सः मनसि संस्थापयितुम् अर्हति एव। अतः सर्वदा सस्वरपठन अपेक्षया मौनपठने एव अस्माकं ध्यानं भवेत् एव। पठनद्वारा किं भवति, अर्थवहगहनपूर्वकं पठनाय अवकाशप्रकल्पनम्, उचितस्वरेण पठनम्, अविच्छिन्नतया पठनं, विविधभाषागतचिह्नान् दृष्ट्वा अपि पठनकौशलं सम्पादनीयं। पठनस्य कार्यं यदा कुर्मः तदा किं किं भवेत् अस्माकं मनसि इत्युक्ते अर्थ अवगहन, यथा पठामः केवलम् एवं पठित्वा गन्तव्यं न, अर्थ अवगहन इत्युक्ते अर्थं ज्ञात्वा पठनाय अवकाशः प्रकल्पनीयमेव छात्राणां कृते। सः छात्रः यथा कथञ्चित् अपि तस्य शब्दस्य अर्थं तस्य शब्दस्य ज्ञातव्यम् इति चिन्तयित्वा पठनीयमेव। उचितस्वरेण पठनीयं। यदि एकं विषयं प्रथमवाक्यं पुनरेकवारम् अवगच्छन्तु, छात्रः यदि एकं विषयं पठति तर्हि तं विषयस्य तस्य वाक्यस्य किम् अर्थं तस्य यथा ज्ञानं भविष्यति, तदर्थम् अस्माकं सर्वदा अवकाशः इत्युक्ते प्रयासः भवेत् एव। परवर्ती समये भवति उचितस्वरेण पठनं, यथा सर्वे पठन्ति तथा न। यदि श्लोकः अस्ति स्वरेण सह पठनीयं, गद्ये अस्ति चेत् तत्र किं यति प्यति विराम इत्यादि चिह्नानाम् अपि विषये चिन्तयित्वा पठनम्। अविच्छिन्नतया पठनम् इत्युक्ते नान् स्टाप् पठनीयं, कुत्रापि विरामः न नेतव्यः, विरामस्थाने नेतव्यः, अन्यथा अन्य कुत्रापि विरामः न नीत्वा एव पठनीयमेव। विविधभाषागतचिह्नानि दृष्ट्वा पठनस्य कौशलं सम्पादनीयं। चिह्नानि इत्युक्ते यत्र अर्धविरामः अस्ति तत्र अर्धविरामः नेतव्यः, विरामस्थाने पूर्णविरामः नेतव्यः, यत्र आश्चर्यवाचकचिह्नः तत्रापि तथैव उच्चारणं करणीयम्। अतः विविधभाषागतचिह्नानि दृष्ट्वा अपि पठनकौशलमपि अस्माभिः सम्पादनीयमेव। अग्रे पश्यन्तु, छात्राणां पठनकौशलस्य विकासार्थं प्रारम्भिकसमये वर्णमालाविधिः इत्युक्ते प्रारम्भिकसमये वर्णमालाज्ञानं दद्मः। द्वितीयशब्दशिक्षणविधिः, परवर्तिसमये शब्दानाम् अपि अभ्यासाय दद्मः। तृतीय वाक्यशिक्षणविधिः दद्मः। अनन्तरं तृतीयस्थाने किं वाक्यानाम् अभ्यासार्थं दद्मः। अनेन छात्रस्य किं भवति, पठनगतशुद्धताम् आगच्छति, पठनक्षेत्रे अपि सः मूर्धन्यस्थानमपि प्राप्नोति एव। इदानीम् एतदेव आसीत् पठनकौशलसम्पर्के। साम्प्रतिकसमये केचन परीक्षागतप्रश्नाः सन्ति, परीक्षादृष्ट्या तान् प्रश्नान् केवलम् एकवारम् अवलोकनं कुर्मः। यथा शक्यं भवन्तः यदि सम्भवन्ति चेत् एतदपि लिङ्क् शेर् कर्तुमपि अर्हन्ति। अर्थम् अज्ञात्वा पठनं कीदृशं पठनं भवति, सामान्यपठनं, मन्दपठनं, द्रुतपठनं, लयपठनं। पश्यन्तु 2018 तम वर्षे एव OSSTT मध्ये प्रश्नपत्रे आसीत् एव, अर्थम् अज्ञातपठनं कीदृशं पठनम् अस्ति, सामान्यपठनं, मन्दपठनं, द्रुतपठनं, लयपठनं। पश्यामः चेत् तत्र समीचीनविकल्पः भवति मन्दपठनम् इति। अर्थं यदि भवन्तः न ज्ञात्वा पठन्ति तर्हि तादृशं पठनं किं भवति, मन्दं चलति एव, बहु स्लो भवन्तः पठिष्यन्ति, तस्य अर्थमेव भवतः ज्ञानं न आगच्छति। परवर्ती अस्ति विना शब्दं पठनं। 2019 तम OSSTT मध्ये एव आसीत् एव। विना शब्दं पठनं किम् उच्यते, आख्यरिकः, गृहपठनं, सस्वरपठनं, मौनपठनं। पश्यामः चेत् तत्र समुचितविकल्पः भवति एव मौनपठनं। विना शब्दं पठनं किम् उच्यते, मौनपठनम् इत्येव उच्यते एव। आख्यरिकपठने किं भवति, एकमेकम् अक्षरं दृष्ट्वा पठन्ति। सस्वरपठने स्वरं गच्छति, किन्तु मौनपठने शब्दमेव न आगच्छति। अतः सम्यक् विकल्पत्र किं भवति, मौनपठनम् इति एव भवति। विना शब्देन पठनं मौनपठनम् इति। परवर्ती पुनश्च अन्तिमप्रश्नः 2019 तम वर्षे आसीत् एव। श्रेणीगृहनिकटे उच्चाङ्गस्वरपाठश्रवणे डेस् रुच्यति।
अत्र सम्यक् किं भवति, बाधां सृजति। यदि श्रेणीगृहनिकटे यदि उच्चस्वरेण कश्चन पठति तेन किं भवति, कक्षापाठनक्षेत्रे एव बाधा सृष्टिः भवति। अतः सम्यक् विकल्पः अत्र बाधाम् इति भवति एव। मित्राणि, एतद् अद्यतनसत्रमासीत् यत्र वयं पठनकौशलसम्पर्के सम्यक् रूपेण चर्चितवन्तः। अग्रे लेखनकौशलसम्पर्के चर्चयामः, परवर्ती समये पद्धतीनां सम्पर्के चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। नमस्कारः, शुभरात्रि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः।